नमो राधपतये नमो गणपतये नमः प्रमदपतये नमस्ते सुरंगोदराजीकदण्डाय विघ्नविनाशिने शिवसुताय श्रीमन्मूलये नमो नागरं सुरवन्दे नमो लंकोदरं सुन्दरप्रसन्नमदगं दलुतों व्यालोकनं दानि सुन्दरशोभाकरं वन्दे दैवतारुपन्दरमतिं श्रीकृतं कामदम् ओम ब्रह्मा विष्णु गुरुदेव महेश्वर साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः गुरुवे सर्वलोकानां विपये अपरोगिणां प्रपये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः सदाशिवसमारम्भां श्रीकण्ठाचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां सद्गुरुवर्णारविन्दाभ्यो नमः विश्वदेवतेभ्यो गुरुदेवतेभ्यो नमः ओम लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं नर्तासि त्वमेव केवलं नर्तासि त्वं साक्षादात्मा विनित्यं स्थितं वच्मि सत्यं वच्मि अवक्तं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवाञ्छानुशिष्यम् अवपश्चातात् अवपुरस्तात् अवदक्षिणातात् अवाधरातात् अवामुचानुशिष्यम् अवचोर्ध्वपातात् अवदक्षिणातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्गमयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्यं वरणादितरनन्दरः अनुस्वारपरतरार्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्यरूपं दकारो मध्यं रूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपम् नादावन्दानं दन्दितावन्तिः ईशा गणेश विद्या गणकसिद्धिर्गायत्रिछन्दः श्रीमहागणपतिर्देवता एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्विभ्राणं मूषकद्वयं रक्तं लम्बोदरं शूर्पणकर्णकं रक्तवाहकं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं प्रकृते पुरुषार्थनं गीतं ध्ययत्युनित्यं स योगी योगिनां परः नमो राधपतये नमो गणपतये नमः प्रमदपतये नमस्ते सुरंगोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः श्रीमः गणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीरण्यगर्भाभ्यां नमः रुद्राभ्यां नमः मातृपित्रे रणकमलेभ्यो नमः इष्टदेवतेभ्यो नमः कुलदेवतेभ्यो नमः ग्राम देवतेभ्यो नमः देवताभ्यो